ओम नमो भगवते वासुदेवाय। जयतु संस्कृतं जयतु भारतं चैनले भवतां सर्वेषां सुस्वागतम्। अलङ्कारशास्त्रस्य पूर्वस्मिन् वीडियो इत्यस्य प्रथमभागे अलङ्कारशास्त्रस्य संक्षिप्तपरिचयः आलोचना कृता अस्ति। अद्य अस्माकम् आलोच्यविषयम् अस्ति परीक्षाोपयोगी छात्राणां कृते अलङ्कारशास्त्रस्य प्रश्नोत्तरीपर्वणः प्रथमभागः। अस्य प्रथमभागस्य प्रथमप्रश्नः अस्ति काव्यशास्त्रे सौन्दर्यत्वेन अङ्गीक्रियते किम्? गुणः, रसः, रीतिः, अलङ्कारः। अस्य उत्तरं भवान् कथयतु। अस्य उत्तरं भवति अलङ्कारः। द्वितीयप्रश्नः अस्ति सौन्दर्यम् अलङ्कारः इति कः मन्यते? मम्मटः, वामनः, विश्वनाथः, भामहः। अस्य उत्तरं भवती कथयतु। अस्य उत्तरं वामनः। तृतीयप्रश्नः अस्ति काव्ये सौन्दर्यवर्धकं तत्त्वं किं मतम्? अलङ्कारः, रसः, रीतिः, छन्दः। अस्य उत्तरं भवान् कथयतु। अस्य उत्तरं भवति अलङ्कारः। चतुर्थप्रश्नः काव्य शोभाकरान् धर्मान् अलङ्कारान् प्रचक्षते इति अलङ्कारपरिभाषा कस्य वर्तते? मम्मटस्य, विश्वनाथस्य, दण्डिनः, वामनस्य। अस्य उत्तरं भवती कथयतु। अस्य उत्तरं भवति दण्डिनः। कस्मिन् पुराणे अलङ्काररहितं काव्यं विधवेव निरूपितम्? अग्निपुराणे, नारदपुराणे, पद्मपुराणे, भविष्यपुराणे। अस्य उत्तरं भवान् कथयतु। अस्य उत्तरं भवति अग्निपुराणे। षष्ठं प्रश्नः अस्ति उपकुर्वन्ति तं सन्तं ये अङ्गदारेण जातुचित् हारादिवत् लङ्कारस्ते नुप्रास उपमादयः इति केन प्रोक्तम्? विश्वनाथेन, मम्मटेन, वामनेन, भामहेन। अस्य उत्तरं भवान् कथयतु। अस्य उत्तरं भवति मम्मटेन। सप्तम प्रश्नः अस्ति शब्दार्थयोर्स्थिता ये धर्माः शोभातिशायिनः रसादीन उपकुर्वन्तः लङ्कारास्ते अङ्गादिवत् इति वचनं कस्य अलङ्कारविदस्य? विश्वनाथस्य, मम्मटस्य, भामहस्य, वामनस्य। अस्य उत्तरं भवती कथयतु। अस्य उत्तरं विश्वनाथस्य। अष्टम प्रश्नः अस्ति निम्नलिखितेषु शब्दालङ्काराः नास्ति? अनुप्रासः, जमकं, वक्रोक्तिः, विशेषोक्तिः। अस्य उत्तरं भवती कथयतु।
अस्य उत्तरं भवति विशेषोक्तिः। नवम प्रश्नः अस्ति निम्नलिखितेषु को अलङ्कारः शब्दगतः वर्तते? उपमा, यमकम्, उत्प्रेक्षा, रूपकम्। अस्य उत्तरं भवान् कथयतु। अस्य उत्तरं भवति यमकम्। दशम प्रश्नः अस्ति निम्नलिखितेषु अर्थगत अलङ्कारः कः? वक्रोक्तिः, पुनरुक्तपदाभ्यासः, चित्रालङ्कारः, दृष्टान्तः। अस्य उत्तरं भवती कथयतु। अस्य उत्तरं भवति दृष्टान्तः। आचार्य विश्वनाथेन कति शब्दालङ्काराः मताः? 5, 6, 7, 9। अस्य उत्तरं भवती कथयतु। अस्य उत्तरं 7। 12 प्रश्नः आचार्य विश्वनाथेन साहित्यदर्पणे कति अर्थालङ्काराः मताः? 20, 44, 60, 75। अस्य उत्तरं भवान् कथयतु। अस्य उत्तरं भवति 75। 13 प्रश्नः निम्नलिखितेषु शब्दार्थगतः अलङ्कारः अर्थात् उभयालङ्कारः कः? उपमा, श्लेषः, उत्प्रेक्षा, अनुप्रासः। अस्य प्रश्नस्य उत्तरं भवती कथयतु। अस्य उत्तरं श्लेषः। 14 प्रश्नः आदौ रिक्तस्थानम् अनन्तरं शब्दसाम्यं वैषम्येऽपि सरस्य यत् इत्यत्र रिक्तस्थाने समुचितं विकल्पं किम्? अनुप्रासः, उपमा, निदर्शना, यमकम्। अस्य उत्तरं भवान् कथयतु। अस्य उत्तरं भवति अनुप्रासः। 15 प्रश्नः वर्णसाम्यमुच्यते। उपमा, यमकम्, अनुप्रासः, उत्प्रेक्षा। अस्य उत्तरं भवान् कथयतु। अस्य उत्तरं भवति अनुप्रासः। 16 प्रश्नः साहित्यदर्पणे अनुप्रासस्य कृतिभेदाः वर्णिता। 3, 4, 5, 7। अस्य उत्तरं भवती कथयतु। अस्य उत्तरं भवति 5। 17 प्रश्नः यत्र व्यञ्जनानाम् अनेकवारम् आवृत्तिः भवति तत्र क्रीदिश अनुप्रासः विज्ञेयः। श्रुत्यानुप्रासः, वृत्त्यनुप्रासः, लाटानुप्रासः, छेकानुप्रासः। अस्य उत्तरं भवान् कथयतु। वृत्त्यनुप्रासः। 18 अर्थात अंतिम प्रश्नः तुल्यस्थानवतां व्यञ्जनानाम् आवृतौ क्रीदिश अनुप्रासः भवति। छेकानुप्रासः, वृत्त्यनुप्रासः, श्रुत्यनुप्रासः, लाटानुप्रासः। अस्य उत्तरं भवती कथयतु। अस्य उत्तरं भवति শ্রুত্যানুপ্রাসः। আপনাদের এই ভিডিওটি যদি ভালো লাগে তাহলে লাইক অবশ্যই করবেন এবং সঙ্গে সঙ্গে সাবস্ক্রাইব অবশ্যই করবেন, কারণ আমাদের কোনো নতুন ভিডিও আপলোড হলে নোটিফিকেশনের মাধ্যমে আপনাকে জানানো হবে।
আর যদি কোনো প্রশ্ন থাকে তাহলে কমেন্ট বক্সে অবশ্যই করবেন। ধন্যবাদ।